ओम नमो वेंकटेशाय श्री श्रीनिवास परब्रह्मणे नमः। सत्यं सत्यं पुनः सत्यं उद्धृत्य भुजमुच्यते। वेदाच्छास्त्रं परं नास्ति न दैवं केशवात् परं। आलोड्य सर्वशास्त्राणि विचार्य च पुनः पुनः। इदमेकं सुनिष्पन्नं ध्येयो नारायण सदा। नित्य वेद पारायण भागंगा कृष्ण यजुर्वेद पारायण दांट्लो ऐदव कांड एडव प्रश्न पारायण चेयबोतुन्नामु। श्री वेदव्यासुडु चेप्पिन श्लोकमु महाभारतंलो इवि सत्यं सत्यं पुनःसत्यं उद्धृत्य भुजमुच्यते। वेदाच्छास्त्रं परं नास्ति न दैवं केशवात् परं। सत्यमु सत्यमु पुनःसत्यमु सत्यमे चेबुतुन्नानु मल्ली मल्ली चेबुतुन्नानु इदि सत्यमे। अदि काकुंडा इंका उद्धृत्य भुजमुच्यते भुजान्नि पैकेति चेबुतुन्नानु इदि सत्यमु इदि అని ఏమంటున్నాడంటే వేదాచ్ఛాస్త్రం పరం నాస్తి, వేదానికి మించిన శాస్త్రము వేరే ఒక గ్రంథము కానీ లేదు. నదైవం కేశవాత్ పరం, కేశమునికి మించిన దైవము లేదు అని అంటున్నాడు వేదవ్యాసుడు. అతనికి వేదవ్యాసుడు అనే ఒక పేరే వచ్చింది తప్ప ఇతిహాస వ్యాసుడు, పురాణ వ్యాసుడు, లేకుంటే వేరే స్తోత్ర వ్యాసుడు అని కానీ పేరు ఆయన పెట్టుకోలేదు, రాలేదు కూడా ఆయనకి. ఎందుకంటే వేదాచ్ఛాస్త్రం పరం నాస్తి అని ఆయనే చెప్పాడు కాబట్టి. వేదానికి మించిన అన్నిటికీ ఆధారము వేదమే తప్ప వేదంలో దీన్ని చూసి చెప్పారు అని చెప్పలేరు. ఎందుకంటే అన్నిటికీ ఆధారము మూలభూతము వేదమే. అలాగే నదైవం కేశవాత్ పరం, కేశమునికి మించిన దైవం లేదు అని అంటున్నాడు. ఆలోడ్య సర్వశాస్త్రాణి విచార్య చ పునఃపునః ఇదమేకం సునిష్పన్నం ధ్యేయో నారాయణ సదా అని అంటున్నాడు. అన్ని శాస్త్రాలని ఆలోడ్య సర్వశాస్త్రాన్ని విచార్య చ పునఃపునః మళ్ళీ మళ్ళీ విచారించినా కూడా, ఎన్నిసార్లు తిప్పివేసినా కూడా ఇదమేకం సునిష్పన్నం నారాయణ ధ్యానము కంటే మించినది లేదు, ధ్యేయో నారాయణ సదా అని అంటున్నాడు ఆయన. శాస్త్రములు ఎన్ని వేదములు ఎన్ని పురాణములు తిప్పి తిప్పి చూసినా కూడా ధ్యేయో నారాయణ సదా అనే ఒక వాక్యము కంటే వేరే పైన ఏమీ ఆయనకి తోచలేదంట. ఆయనకంటే ఇంకా ఎక్కువ చదివిన వాళ్ళు, మనకి చదువు ఒకటి ఉంది అంటే ఆయన చెప్పినవి అంతా మనకు, వాటిల్లోకంతా మళ్ళీ మళ్ళీ విచారించి చెబుతున్నాడు ఆయన. వేదాచ్ఛాస్త్రం పరం నాస్తి అని, అలాగే ధ్యేయో నారాయణ సదా అని అంటున్నాడు. అట్టి వేద పారాయణము భక్తి శ్రద్ధతో సుస్పష్టంగా స్వరపూరితంగా చెబుతున్నాము. అదే భక్తి శ్రద్ధతో మీరు కూడా శ్రవణం చేసి సకల శ్రేయస్సుని పొందాలని కోరుకుంటూ ఇదో ఈరోజు వేద పారాయణము మొదలు పెడుతున్నాము. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఇంద్రస్య వజ్రః వజ్రోసి సీతార్త్రఘ్నః వార్త్రఘ్నస్త్వజా వార్త్రఘ్నస్తి రూపాః తనూపానః ప్రతిస్పశః తనూపా ఇది తనూపాః ప్రతిస్పశః ప్రతిస్పశ ఇది ప్రతిస్పశః యోనః నః పురస్తాత్ పురస్తాత్ దక్షిణతః దక్షిణతః పశ్చాత్ పశ్చాదుత్తరతః ఉత్తరతో ఘాయుః సంయత్తా ఆసన్ సంయత్తా
दिभ्यः दिभ्यः दिभ्य इति दिकेभ्यः आबाधन्ता आबाधन्ततान् तान् देवाः देवा इश्वाः इश्वा च वज्रेण वज्रेण च चापानुदन्ता अनुदन्तयत् वज्रिणीरुपदधाति उपदधाति इश्वा उपदधाति इत्युपादधाति इश्वा चैव एव तत् तद्वज्रेण वज्रेण च यजमानः भ्रातृव्यान् भ्रातृव्यानपानुदते नुदते दिक्षु दिक्षूपादधाति दधाति देवपुराः देवपुरा एव देवपुरा इति देवपुराः एवैताः एतास्तनूपानि तनूपानिः परि तनूपानिरिति तनूपानिः पर्योहते अग्ना विष्णु अग्ना विष्णु सदोषसा अग्ना विष्णु इत्यग्ना विष्णु सदोषसेमाः सजोषसेति सा जोषसा इमा वर्धन्तु वर्धन्तु वाङ्गिरः इति गिरः युर्नैर्वाजेभिः वाजेभिरा आगतम् गतमिति गतम् ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति यत् यन्ना देवतायै देवतायै जुह्पति जुह्पत्यथा इन्देवत्या इन्देवत्यावसोः इन्देवत्येति किम् देवत्या वसोर्धारा धारेति इत्यग्निः अग्निर्वसुः वसुस्तस्यास्यैषा एषा धारा धारा विष्णुः विष्णुर्वसुः वसुस्तस्यास्यैषा एषा धारा धाराग्ना वैष्णव्या आग्ना वैष्णव्यर्चा आग्ना वैष्णव्येत्याग्ना वैष्णव्या चावसोर्धारा धारा अञ्जुहोति जुहोति भागधेयेन भागधेयेनैव भागधेयेनेति भागाधेयेन एनौ समर्थयति अर्थयत्यथो एताथो इत्यथो एतावेवाहुतिम् आहुतिमायतनवति आहुतिमित्याहुतिम् आयतनवतीम् करोति आयतनवतीमित्यायतनावती करोति यत्कामः यत्काम एनाम इति यत् कामः एनाञ्जुहोति जुहोति तत् तदेव एवावरुन्धे रुन्धे रुद्रः रुद्रो वै वा एषः एषयत् यदग्निः अग्निस्तस्यास्यैते एते तनुवौ एते इत्येते तनुवौ घोरा घोरान्या अन्या शिवा शिवान्या अन्यायत् यच्छतरुद्रीयम् शतरुद्रीयम् जुहोति शतरुद्रीयमिति शतारुद्रीयम् जुहोति यायैव देवास्यास्य घोरा घोरा तनूः तनूस्तान्तेन तेन शमयति शमयति यत् यद्वसोः वसोर्धारा धाराञ्जुहोति जुहोति यायैव देवास्यास्य शिवा शिवा तनूः तनूस्तान्तेन तेन प्रीणाति प्रीणाति यः यो वै वसोः वसोर्धारायै धारायै प्रतिष्ठा प्रतिष्ठां वेदा प्रतिष्ठामिति प्रतिष्ठा वेद प्रति प्रत्येव एव तिष्ठति तिष्ठति यत् यदाज्यम् आज्यमुच्छिष्येत शिष्येत तस्मिन्नुच्छिष्येते इत्युत्शिष्येत तस्मिन् ब्रह्मौदनम् ब्रह्मौदनम् पचेत् ब्रह्मौदनमिति ब्रह्मा ओदनम् पचेत्तम् तं ब्राह्मणाः ब्राह्मणाश्चत्वारः चत्वारः प्राश्नीयुः अश्नीयुरेषः एष वै मा अग्निः अग्निर्वैश्वानरः वैश्वानरो यत् यद्ब्राह्मणः ब्राह्मण एषा एषा खलु खलु वै मा अग्नेः अग्नेः प्रिया प्रिया तनूः तनूर्यत् यद्वैश्वानरः वैश्वानरः प्रियाया प्रियायामेव तनुवां प्रति प्रतिष्ठापयति स्थापयति चतस्रः चतस्रो धेनोः
धेनुर्दद्यात् दद्यात् ताभिः ताभिरेव एव यजमानः यजमानो मुष्मिन्नो अमुष्मिल्लोके लोके अग्निम् अग्निम् दुहे दुहैति दुहे चित्तिम् जुहोमि जुहोमि मनसा मनसा घृतेन घृतेनेति इत्याह आहादाभ्या आदाभ्या वै वै नामा नामैषा एषा हुतिः आहुतिर्वैश्वकर्मणि आहुतिरित्याहुतिः वैश्वकर्मणि वैश्वकर्मणीति वैश्वकर्मणि नैनम् एनम् चिक्यानम् चिक्यानम् भ्रातृव्यः भ्रातृव्यो दभ्नोति दभ्नोत्यथो देवताः अथो इत्यथो देवता एव एवावरुन्धे रुन्धेऽग्ने अग्नेतम् अद्याद्येति पङ्क्त्या जुहोति जुहोति पङ्क्त्या पङ्क्त्याहुत्या आहुत्या यज्ञमुखम् आहुत्येत्याहुत्या यज्ञमुखमा यज्ञमुखमिति यज्ञामुखम् आरभते रभते सप्ता सप्तते अग्ने अग्ने समिधः समिधः सप्ता समिध इति संविधः सप्त जिह्वाः जिह्वा इति याः आहोत्राः होत्रा एव एवावारुन्धे रुन्धेऽग्निः अग्निर्देवेभ्यः देवेभ्योपाक्रामतु अक्रामद्भागधेयम् भागधेयमिच्छमानः भागधेयमिति भागधेयम् इच्छमानस्तस्मै तस्मा एतत् एतद्भागधेयम् भागधेयम् भागधेयमिति भागधेयम् प्रायच्छन् अयच्छन्नेतत् एतद्वै मा अग्नेः अग्नेरग्निहोत्रम् अग्निहोत्रमेतर्हि अग्निहोत्रमित्यग्निहोत्रम् एतर्हि खलु खलु वै मा एषः एष जातः जातो यर्हि यर्हि सर्वः सर्वश्चितः चितो जाताय जातायैव एवास्मै अस्मा अन्नम् अन्नमपि अपि दधाति दधाति सः एनम् एनम् प्रीतः प्रीतः प्रीणाति प्रीणाति वसीयान् वसीयान् भवति भवति ब्रह्मवादिनः ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति यत् यदेषः एष गार्हपत्यः गार्हपत्यश्चीयते गार्हपत्य इति गार्हपत्यः चीयतेऽथवनीयः आहवनीय इति आहवनीय इत्याहवनीयः इत्यसौ असावादित्यः आदित्य इति ब्रूयात् ब्रूयादेतस्मिन् एतस्मिन्हि सर्वाभ्यः सर्वाभ्यो देवताभ्यः देवताभ्यो जुह्वति जुह्वतियः एवम् एवम् विद्वान् विद्वान् अग्निम् अग्निम् चिनुते चिनुते साक्षात् साक्षादेव साक्षादिति साक्षात् एव देवताः देवता रुध्नोति रुध्नोत्यग्ने अग्ने यशस्विन् यशस्विनु यशसा यशसेमम् इममर्पय अर्पयेन्द्रावती इन्द्रावतीमपचिति इन्द्रावतीमिति इन्द्रावती अपचिति विहा अपचितिमित्यपाचिति इहावः हेति वः अयम् मूर्धा मूर्धा परमेष्ठी परमेष्ठी सुवर्चाः सुवर्चाः समानानाम् सुवर्चा इति सुवर्चाः समानानामुत्तमश्लोकः उत्तमश्लोको अस्तु उत्तमश्लोक इत्युत्तमा श्लोकः अस्त्वित्यस्तु भद्रम् पश्यन्तः पश्यन्त उपासेतुः सेतुरग्रे अग्रे तपः तपो दीक्षा दीक्षा मृषयः मृषयः सुवर्विदः सुवर्विद इति सुमहाविदः ततः क्षत्रम् क्षत्रम् बलम् बलमोजः ओजश्च जातम् जातम् ततु तदस्मै अस्मै देवाः देवा अभि अभिसम् सन्नमन्तु नमन्तु माता विधाता विधाता परमा धातेति विधाता परमोता उत सन्दृक् सन्दृक्
संदृगति संदृग प्रजापतिः परमेष्ठि प्रजापतिरिति प्रजापतिः परमेष्ठि विराजा विराजेति विराजा सोमाश्छन्दागुंसि छन्दागुंसि निविदः निविदो मे निविद इति निविदः आहुरे तस्मै तस्मै राष्ट्रम् राष्ट्रमभि अभिसं सन्नमाम नमामेति नमाम अभ्यावर्तध्वमुपा अभ्यावर्तध्वमित्यभि आवर्तध्वम् उपमा एता साकम् साकमयम् अयगुं शास्ता शास्ताधिपतिः अधिपतिर्वः अधिपतिरित्यधिपतिः ओ अस्तु अस्त्वित्यस्तु अस्य विज्ञानम् विज्ञानमनो विज्ञानमिति विज्ञानम् अनुसं सगुं रभध्वम् रभध्वमिमम् इमं पश्चात् पश्चादनो अनुजीवाथ जीवाथ सर्वे सर्व इति सर्वे राष्ट्रभृत एताः राष्ट्रभृत इति राष्ट्राभृतः एता उपाधाति धात्येषा एषा वै अग्नेः अग्नेश्चितिः राष्ट्रभृत् राष्ट्रभृत्तया राष्ट्रभृदिति राष्ट्राभृत् यैव एवास्मिन् अस्मिन् राष्ट्रम् राष्ट्रम् दधाति दधाति राष्ट्रम् राष्ट्रमेव एव भवति भवति नास्मात् अस्माद्राष्ट्रम् राष्ट्रम् भ्रगुंशते भ्रगुंशत इति भ्रगुंशते यथा वै वै पुत्रः जातः जातो म्रियते म्रियत एवम् एवम् वै एषः एषम् म्रियते म्रियते यस्य यस्याग्निः अग्निरुक्षः उद्वायति उद्वायति यत् उद्वायतीत्युद्वायति यन्निर्मन्थ्यम् निर्मन्थ्यम् कुर्यात् मन्थ्यमिति निः मन्थ्यम् कुर्याद्विच्छिञ्जात् छिञ्जात् भ्रातृव्यम् भ्रातृव्यमस्मै अस्मै जनयेत् जनयेत् सः स एव पुनः पुनः परीभ्यः परीभ्यस्वात् परीभ्य इति परीभ्यः स्वादेव एवैनम् योनेः योनेर्जनयति जनयति नास्मै अस्मै भ्रातृव्यम् भ्रातृव्यम् जनयति जनयति तमः तमो वै एतम् एतम् गृह्णाति गृह्णाति यस्य यस्याग्निः अग्निरुक्षः मुख्य उद्वायति उद्वायति मृत्युः उद्वायति इत्युद्वायति मृत्युस्तमः तमः कृष्णम् कृष्णम् वासः वासः कृष्णा कृष्णा धेनुः धेनुर्दक्षिणा दक्षिणा तमसा तमसैव एव तमः तमो मृत्युम् मृत्युमप अवहते हते हिरण्यम् हिरण्यम् ददाति ददाति ज्योतिः ज्योतिर्वै वै हिरण्यम् हिरण्यम् ज्योतिषा ज्योतिषैव एव तमः तमोप अपहते हरेऽथो अथो तेजः इत्यथो तेजो वै वै हिरण्यम् हिरण्यम् तेजः तेज एवात्मन् आत्मन् धत्ते धत्ते सुवः सुवर्णः धर्मः धर्म स्वाहा स्वाहा सुमः सुवर्णः आर्कः स्वाहा स्वाहा सुमः सुवर्णः शुक्रः शुक्र स्वाहा स्वाहा सुमः सुवर्णः ज्योतिः ज्योति स्वाहा स्वाहा सुमः सुवर्णः सूर्यः सूर्य स्वाहा स्वाहार्कः अर्को वै एषः एष यतो यदग्निः अग्निरसौ असावादित्यः आदित्यो अश्वमेधः अश्वमेधो यत् अश्वमेध इत्यश्वमेधः यदेताः आहुतिः आहुतिर्जुहोति आहुतिरित्याहुतिः जुहोत्यर्काश्वमेधयोः अर्काश्वमेधयोरेव अर्काश्वमेधयोरित्यर्का अश्वमेधयोः एव ज्योतिगुंषि ज्योतिगुंषि सं सन्दधाति धात्येषः एषः हतो वै अर्काश्वमेधी अर्काश्वमेधी यस्य अर्काश्वमेधीत्यर्का अश्वमेधी यस्यैतत् एतदग्नौ अग्नौ क्रियते क्रियत आपः आपो वै इदम् इदमग्रे अग्रे सलिलम् सलिलमासीत् आसीत् सः एताम् एताम् प्रजापतिः प्रजापतिः प्रथा
प्रथमा प्रजापतिरिति प्रजापतिः प्रथमां चितिम् चितिमवश्यत् अवश्यत्ता तामुपाधत्ता धत्त तत् इयमभवत् अभवत्तम् तम् विश्वकर्मा विश्वकर्मा ब्रवीत् विश्वकर्मेति विश्वकर्मा ब्रवीतुपात्वा आयामि आयामीति दिनानेहा लोकः लोकोऽस्ति अस्तीति अब्रवीत् अब्रवीत् सः एतान् द्वितीयान् चितिम् चितिमपश्यत् अवश्यत्ता तामुपाधत्ता धत्त तत् अन्तरिक्षम् अन्तरिक्षमभवत् अभवत् सः यज्ञः प्रजापतिम् प्रजापतिमब्रवीत् प्रजापतिमिति प्रजापतिम् अब्रवीदुपात्वा यानि अयानीति लोकः लोकोऽस्ति अस्मीति इत्यब्रवीत् अब्रवीत् सः विश्वकर्माणम् विश्वकर्माणमब्रवीत् विश्वकर्माणमिति विश्वकर्माणम् अब्रवीदुपात्वा आयानि अयानीति केन मापयिष्यसि उपयिष्यसीति उपयिष्यसीत्युपा ऐष्यसि इति श्याभिः श्याभिरिति अब्रवीत् अब्रवीत्तम् ्याभिः शिष्याभिरुपैत् उपैत्ताः उपैदित्युपा ऐतादुपाधत्ता तताः तादिशः भवन् भवन् सः परमेष्ठी परमेष्ठी प्रजापतिम् प्रजापतिमब्रवीत् प्रजापतिमिति प्रजापतिम् अब्रवीदुपात्वा आयानि अयानीति दिनानेहा लोकः लोकोऽस्ति अस्तीति ब्रवीत् अब्रवीत् सः विश्वकर्माणम् विश्वकर्माणम् च विश्वकर्माणमिति विश्वकर्माणम् च यज्ञम् यज्ञम् च अब्रवीत् अब्रवीदुपा आयानि आयानीति दिनानेहा लोकः लोकोऽस्ति अस्तीति ब्रूता ब्रूता कोऽसः एतान् तृतीया तृतीयाम् चितिम् चितिमपश्यत् अवश्यत्ता तामुपाधत्ता धत्त तत् असौ असावभवत् सः आदित्यः आदित्यः प्रजापतिम् प्रजापतिमब्रवीत् प्रजापतिमिति प्रजापतिम् अब्रवीदुपात्वा आयानि आयानीति दिनानेहा लोकः लोकोऽस्ति अस्तीति इत्यब्रवीत् अब्रवीत् सः विश्वकर्माणम् विश्वकर्माणम् च विश्वकर्माणमिति विश्वकर्माणम् च यज्ञम् यज्ञम् च अब्रवीत् अब्रवीदुपायानि अयानीति दिनानेहा लोकः लोकोऽस्ति अस्तीति इत्यब्रूता ब्रूतागुंसः परमेष्ठिनम् परमेष्ठिनमब्रवीत् अब्रवीदुपायानि अयानीति केन मा उपैष्यसीति उपैष्यसीत्युपा ऐष्यसि लोकम् प्रणया लोकम् प्रणयेति लोकम् प्रणयेति लोकम् प्रणया ब्रवीत् ब्रवीत्तम् लोकम् प्रणया लोकम् प्रणयोपैत् प्रणयेति लोकम् प्रणया उपैतस्मात् उपैदित्युपा ऐत् तस्मादयातयाम्नि अयातयाम्नि लोकम् प्रणायातयाम्नि यातयामि लोकम् प्रणायातयामा लोकम् प्रणेति लोकम् प्रणायातयामाहि यातयामेत्ययातायामाः यसौ सावादित्यः आदित्यस्तादृषयः ऋषयो ब्रुवन् ब्रुवन्नुपावः आयामायामेति केन केन नः उपैष्यथ उपैष्यथेति उपैष्यथेत्युपा ऐष्यथ भूम्नाब्रुवन् ब्रुवन्ताभ्याभ्याम् चिरीभ्यामुपायन् चिरीभ्यामिति चिरीभ्यामुपायन् सः उपायन्नित्युपा आयन्नो पञ्चचिदीकः पञ्चचिदीकः सम् पञ्च
ఏషజుతీకైతి పంచాజుతీకః సమపద్యత పద్యతయః ఏవం ఏవం విద్వాన్ విద్వాన్ అగ్నిం అగ్నిం చినుతే చినుతే భూయాన్ భూయానేవ ఏవ భవతి భవత్యభి అభిమాన్ మాన్ లోకాన్ లోకాన్ జయతి జయతి విదుః విదురేనం ఏనం దేవాః దేవాథో అథో ఏతాసాథో ఇత్యథో ఏతాసామేవ దేవతానాగుంసాయుజ్యం సాయుజ్యం గచ్చతి గచ్చతీతి గచ్చతి వయో వై మా అగ్నిః అగ్నిర్యతు యదగ్నిచిత్ అగ్నిచిత్ పక్షిణః అగ్నిచిదిత్యగ్నిచిత్ పక్షిణోష్ణీయాత్ అష్ణీయాత్ తం నమేవ దేవాగ్నిమ్ అగ్నిమద్యాత్ అద్యాదార్తిమ్ ఆర్తిమా ఆర్చేత్ ఛేత్ సంవత్సరం సంవత్సరం వ్రతం సంవత్సరమితి సంవత్సరం వ్రతం చరేత్ సంవత్సరం సంవత్సర గోహి సంవత్సరమితి సంవత్సరం హి వ్రతం వ్రతం నాది అది పశుః పశుర్వై ఏషః ఏష యత్ యదగ్నిః అగ్నిర్హినస్తి హినస్తి ఖలు ఖలు వై వై తం తం పశుః పశుర్యః ఏనం ఏనం పురస్తాత్ పురస్తాత్ ప్రత్యంచం ప్రత్యంచం ఉపచరతి ఉపచరతి తస్మాత్ ఉపచరతీత్యుపాచరతి తస్మాత్ పశ్చాత్ పశ్చాత్ ప్రాంగ్ ప్రాముపచర్యః ఉపచర్య ఆత్మనః ఉపచర్య ఇత్యుపాచర్యః ఆత్మనో హి గుంసాయై హి గుంసాయై తేజః తేజోసి అసి తేజః తేజో మే యచ్ఛ పృథివీ పృథివీ యచ్ఛ యచ్ఛ పృథివ్యై పృథివ్యై మా పాహి పాహి జ్యోతిః జ్యోతిరసి అసి జ్యోతిః జ్యోతిర్మే యచ్చాంతరిక్షం అంతరిక్షం యచ్చాంతరిక్షాత్ అంతరిక్షాన్ మా పాహి పాహి సువః వదసి అసి సువః మే యచ్చా యచ్ఛ దివం దివై యచ్చా యచ్ఛ దివః దివో మా పాహి పాహీతి యాః ఆహైతాభిః ఏతాభిర్వై వా ఇమే లోకాః లోకా విధృతాః విధృతా యత్ విధృతా ఇతి విధృతాః యదేతాః ఏతా ఉపదధాతి ఉపదధాత్ కేషా ఉపదధాతి ఇత్యుపదధాతి ఏషాన్ లోకానాం లోకానాం విధృత్యై విధృత్యై స్వయమాతృణ్ణాః విధృత్యా ఇతి విధృత్యై స్వయమాతృణ్ణా ఉపధాయ స్వయమాతృణ్ణా ఇతి స్వయం ఆతృణ్ణాః హిరణ్యేష్టకాః ఉపాధాయేత్యుపాధాయ హిరణ్యేష్టకా ఉపా హిరణ్యేష్టకా ఇతి హిరణ్యేష్టకాః ధాతి ధాతి మే వై లోకాః స్వయమాతృణ్ణాః స్వయమాతృణ్ణా జ్యోతిః స్వయమాతృణ్ణా ఇతి స్వయం ఆతృణ్ణాః జ్యోతిర్హిరణ్యం హిరణ్యయ్యతు స్వయమాతృణ్ణాః స్వయమాతృణ్ణా ఉపధాయ స్వయమాతృణ్ణా ఇతి స్వయం ఆతృణ్ణాః ఉపధాయ హిరణ్యేష్టకాః ఉపాధాయేత్యుపాధాయ హిరణ్యేష్టకా ఉపదధాతి హిరణ్యేష్టకా ఇతి హిరణ్యేష్టకాః ఉపదధాతీమాన్ ఉపదధాతీత్యుపాదధాతి ఇమానేవా ఏవైతాభిః ఏతాభిర్లోకాన్ లోకాన్ జ్యోతిష్మతః జ్యోతిష్మతః కురుతే కృతేథో అథో ఏతాభిః అథో ఇత్యథో ఏతాభిరేవ ఏవాస్మై అస్మా ఇమే లోకాః లోకాః ప్రభాంతి భాంతియాః యాస్తే అగ్నే అగ్నే సూర్యే సూర్యే రుచః ఉద్యతః ఉద్యతో దివం ఉద్యత ఇత్యుత్ యతః ఆతన్వంతి ఆతన్వంతి రశ్మిభిః ఆతన్వంతి ఇత్యా తన్వంతి రశ్మిభిరితి రశ్మిభిః తాభిః సర్వాభిః సర్వాభిః రుచే రుచే జనాయ జనాయనః కృధి కృధీతి కృధి యావః దేవాః దేవాః సూర్యే సూర్యే రుచః గోషు గోష్వశ్వేషు అశ్వేషు యాః రుచః చైతి రుచః ఇంద్రాగ్నీతాభిః ఇంద్రాగ్నీలీంద్రా అగ్నిః తాభిః సర్వాభిః సర్వాభిరుచం రుచన్నః ధత్త ధత్త బృహస్పతే బృహస్పత ఇతి బృహస్పతే రుచన్నః ధేహి దేహి బ్రాహ్మణేషు బ్రాహ్మణేషు రుచం రుచకుం రాజసు రాజసునః రాజస్పితి రాజసు నస్కృధి కృధీతి కృధి రుచం
विश्वेषु विश्वेषु शूद्रेषु शूद्रेषु मयि धेहि धेहि रुचा रुचम् रुचमिति रुचम् वेधा वै अग्निम् अग्निम् चिज्ञानस्य चिज्ञानस्य यशः यश इन्द्रियम् इन्द्रियम् गच्छति गच्छत्यग्निम् अग्निम् वा वाचितम् चितमीजानम् ईजानम् वा आयतु यदेताः यदा आहुतिः आहुतिर्जुहोति आहुतिरित्याहुतिः जुहोत्यात्मन् आत्मन्नेवा एव यशः यश इन्द्रियम् इन्द्रियम् धत्ते धत्त ईश्वरः ईश्वरो वै एषः एष आर्तिम् आर्तिमार्तोः आर्तोर्यः आर्तोरित्या अर्तोः योऽग्निम् अग्निम् चिन्वन् चिन्वन्नधिक्रामति अधिक्रामति तत् अधिक्रामतीत्यधिक्रामति यामि यामि ब्रह्मणा ब्रह्मणा वन्दमानः वन्दमान इति वारुण्यर्च जुहुयात् जुहुयाच्छान्तिः शान्तिरेव एवैषा एषाग्नेः अग्नेर्गुप्तिः गुप्तिरात्मनः आत्मनो हविष्कृतः हविष्कृतो वै हविष्कृत इति हविः कृतः वा एषः एष यः योऽग्निम् अग्निम् चिदुते चिदुते यथा यथा वै हविः स्कन्दति स्कन्दत्येवम् एवम् वै वा एषः एष स्कन्दति स्कन्दति यः योऽग्निम् अग्निम् चित्वा स्त्रियम् स्त्रियमुपैति उपैति मैत्रावरुण्या उपैतीत्युपायेति मैत्रावरुण्या वीक्षया मैत्रावरुण्येति मैत्रावरुण्या वीक्षया यजेता यजेत मैत्रावरुणता मैत्रावरुणतामेव मैत्रावरुणतामिति मैत्रावरुणता एवोपायेति चात्मनः आत्मनोस्कन्दाय स्कन्दाय यः यो वै अग्निम् अग्निमृतुस्था ऋतुस्थामित्युतोस्था ऋतुरस्मै ऋतुरुतुरित्युतुः ऋतुः अस्मै कल्पमानः कल्पमान एति प्रतीत्येव तिष्ठति तिष्ठति संवत्सरः संवत्सरो वै संवत्सर इति संवत्सरः वा अग्निः अग्निरुतुस्थाः ऋतुस्थास्तस्य ऋतुस्था इत्युतोस्थाः अस्य वसन्तः वसन्तः शिरः ग्रीष्मः ग्रीष्मो दक्षिणः दक्षिणः पक्षः पक्षो वर्षाः वर्षाः पुच्छम् पुच्छकम् शरतु शरदुत्तरः उत्तरः पक्षः उत्तर इत्युत्तरः पक्षो हेमन्तः हेमन्तो मध्यम् मध्यम् पूर्वपक्षाः पूर्वपक्षाश्चितयः पक्षा इति पूर्वपक्षाः अपरपक्षाः पक्षाः पुरीशम् अपरपक्षा इत्यपरा पक्षा अहोरात्राणि अहोरात्राणीष्टकाः रात्राणीत्यहः रात्राणि इष्टका एषः एष वै अग्निः अग्निरुतुस्थाः ऋतुस्थायः ऋतुस्था इत्युतोस्थाः एवम् एवम् वेद वेदर्तुरऋतुः ऋतुरुतुरस्मै ऋतुरुतुरित्युतुः ऋतुः अस्मै कल्पमानः कल्पमान एति प्रति प्रत्येव तिष्ठति तिष्ठति प्रजापतिः प्रजापतिर्वै प्रजापतिरिति प्रजापतिः एतम् एतम् ज्येष्ठ्यकामः ज्येष्ठ्यकामोनि ज्येष्ठ्यकाम इति ज्येष्ठ्या कामः यहत्ता ततः वै सः ज्येष्ठ्यम् ज्येष्ठ्यमगच्छत् अगच्छद्यः एवम् एवम् विद्वान् विद्वान् अग्निम् अग्निम् चिदुते चिदुते ज्येष्ठ्यम् ज्येष्ठ्यमेव एव गच्छति गच्छतीति गच्छति यदा कोतात् समसुस्रोतादित्या कोतात् समसुस्रोद्धृदः समसुस्रोदिति सम् असुस्रोद् वा मनसः संहृतम् संहृतम् चक्षुषः संहृतमिति संहृतम् चक्षुषो वा अनुप्राहि सुकृतस्य सुकृतस्य लोकम् सुकृतस्येति सुकृतस्य यत्र यत्र ऋषयः प्रथमजाः प्रथमजा ये प्रथमजा इति प्रथमाजाः पुराणाः
इति पुराणाः एतकौषधस्थः परी सधस्थेति सधास्थः इति वेददामि यमियम् रमावहात् आवहाच्छेवधिम् आवहादित्या आवहात् शेवधिम् जातवेदाः शेवधिमिति शेवाभिम् जातवेदा इति जाता वेदाः अन्नागन्ता यज्ञपतिः अन्नागन्तेत्यनु आगन्ता यज्ञपतिर्महा यज्ञपतिरिति यज्ञापतिः वो अत्रात्रतम् जानीता जानीता परमे परमे व्योमन् व्योमन् दिवि ओमन् जानीता देदम् एदम् परमे परमे व्योमन् व्योमन् देवाः व्योमन् दिवि ओमन् देवाः सधस्थाः सधस्था विदा सधस्था इति सधास्थाः रूपम् रूपमस्यास्येत्यस्य आगच्छात् आगच्छात् पथिभिः आगच्छादित्या आगच्छात् देवजानैः पथिभिरिति पथिभिः देवयानैरिष्टा पूर्ते देवयानैरिति देवायानैः पूर्ते कृणुता इष्टा पूर्ते इष्टा पूर्ते दादिः आविरस्मै इत्यस्मै सम्प्राच्यमध्वमनो सम्प्रायाताग्ने पथः देवयानान् देवयानान् कृणुध्वम् देवयानानिति देवायानान् कृणुध्वमिति कृणुध्वम् अस्मिन् सधस्थे सधस्थे अधि सधस्थ इति सधास्थे उत्तरस्मिन् उत्तरस्मिन् विश्वे उत्तरस्मिन् नित्युदोतरस्मिन् विश्वे देवाः देवा यजमानः यजमानश्च सीदता सीदतेति सीदता स्तरेण परिधिना स्तरेणेति प्रास्तरेण परिधिना सृचा परिधिनेति परिधिना वेद्या वेद्या च परिहिषा परिहिषेति परिहिषा चेमम् यज्ञम् यज्ञन्नः वहाः सुवः देवेषु देवेषु गन्तवे गन्तव इति गन्तवे यदिष्टम् इष्टम् यत् परादानम् परादानम् यत् परादानमिति परादानम् यद्दत्तम् दन्तय्या दक्षिणा दक्षिणेति दक्षिणा अग्निः अग्निर्वैश्वकर्मणः वैश्वकर्मणः सुवः वैश्वकर्मण इति वैश्वकर्मणः देवेषु देवेषु नः दधत् दधदिति दधत् येन सहस्रम् सहस्रम् वहसि वहसि येन येनाग्ने सर्ववेदसम् सर्ववेदसमिति सर्वा वेदसम् यज्ञम् यज्ञन्नः वहाः सुवः देवेषु देवेषु गन्तवे गन्तव इति गन्तवे येनाग्ने दक्षिणाः दक्षिणा युक्ताः युक्ता यज्ञम् यज्ञम् वहन्ति वहन्तिर्त्विजः इत्युर्त्विजः नेमम् इमै यज्ञम् यज्ञन्नः वहाः सुवः देवेषु देवेषु गन्तवे गन्तव इति गन्तवे येनाग्ने सुकृतः सुकृतः पथा इति सुकृतः पथा मधोः धाराः धाराव्यानशुः व्यानशुरिति वि आनशुः नेमम् इमै यज्ञम् यज्ञन्नः वहाः सुवः देवेषु देवेषु गन्तवे गन्तव इति गन्तवे यत्र धाराः अनपेताः अनपेता मधोः अनपेता इत्यनपायिताः मधोर्घृतस्यास्य च याः या इति याः तदग्निः अग्निर्वैश्वकर्मणः वैश्वकर्मणः सुवः वैश्वकर्मण इति वैश्वकर्मणः सुवर्देवेषु देवेषु नः दधत् दधदिति दधत् हरिः ॐ श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।